नमः मरामदे बताभ्यो नमः स्थानदे बताभ्यो नमः भाष्य देवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो सापरवारसेभ्यो नमः ॐ ब्राह्मणेभ्यो नमः ॐ श्री गुरुचरण कमलेभ्यो नमः ॐ ब्राह्मणाय भ्यो नमः ॐ सग्रन्थे कपिलोगतं कलावचनं द्वादशाने ब्रह्माणादेहनाङ्गं महिमानं सन्मुर्मये साध्याय सन्देवं ध्रुविते स्मालं धङ्गलावृतं तथाज्ञा सर्वदा संतो देवाय गुणवन्दनायतं सर्वतं च विनोदेव संग्राम संकटे चैव शास्त्राणां जायतं अत्र ब्रह्मं ततो देवं कुर्वन्ते महास्त्र सर्वसंतो देवं गणाधिपत्याय नमः वर्गण नमः कार्य सर्वकोटि समप्रभा सर्वगुण कुर्वे देवे सर्वकार्येषु सर्वदा सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण देव गौरी नारायणे नमस्तुते। देवानां प्रसिद्धं ततमिदं ततो देवानां जगृते कामाय धर्मस्य सर्वस्य नायकः सर्वं च लोकं निर्मात्रायण सर्वदा देवं सर्वं नमस्ते लक्ष्मीलते महाविद्ये महारात्रे महादेवे नारायण सरस्वती सुमृते महारात्रे सर्वं च साधिता संतो देव कुर्वन्ते सुखायतां तस्य सुभयमात्राणं सर्वं च सिद्धे कामचुर्भयमविष्कारं विवर्तन्त ततो देव कुर्वन्ते नामं तस्मायतं सुन्दर ससिद्धं चतुर्भुजं पश्यन्तं तद्भावतं वेन्द्रहातं सर्वं च सर्वं कार्यास्य विष्णोको कामकामतं तस्य हृदय हरे ॐ सर्वतस्सङ्कात विष्णो पंच महास्रा देवान् प्रसिद्धिधात्रे ॐ गुरु ब्रह्मा गुरु विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवै नमः। अखंड ज्ञानार्थं ततो देवं कुर्वन्ते सुरासिनः तस्तं तत्पदं दानं तस्मै श्री गुरुवे नमः। ज्ञानार्थं तस् भावतं गृहेतेन ततो देव कुर्वन्ते सुरासिनः। ॐ मः शान्ते कलशाभिषित आवाहित श्री गणेशाय नमः। कलश पर देव प्रेम से दुर्गा मैया की जय। লাইনে কেটে গেল।